वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते हार्दिकं स्वागतं याहरामि। अहं डॉक्टर एस रंगाचार्युलु, आंध्रदेशीयः, तत्रच संस्कृतकलाशालायाः प्रधानाचार्य पदवीं निरूह्य इदानीं निवृत्तोऽस्मि। अद्य सर्वतन्त्र स्वतन्त्रः श्री कौण्डभट्टः तेन विरचिते भूषणसार ग्रंथे मुख्यांशान् पाठयितुम् इदानीं प्रवृत्तोऽस्मि। तत्र आदौ असमस्तनयर्थस्य क्रियायाम् अन्वयः एवं भावलक्षणसप्तम्याः क्रियायाम् अन्वयः, षष्ठीसप्तम्योरपि क्रियायाम् अन्वयः, अंततः क्रियाशब्दस्य कः अर्थः इत्येवं विचारः। इत्येते विषयाः अत्र पठनीयाः, पाठयामि च। आदौ असमस्तनयः क्रियायामेव अन्वयः इत्यंशः। नैसमासः द्विविधः, अनश्वः, अब्राह्मणः, अनुचितम्, अयुक्तम् एवमादयः नैसमासाः प्रसिद्धाः। तत्र द्वैविध्यं वर्तते। प्रसज्यप्रतिषेधः, पर्युदासश्च इति। एतद्वैविध्यं क्रियान्वयमनुसृत्य दृश्यते। यतः प्रसज्यप्रतिषेधे नयः क्रियायामेव अन्वयः, न तु स्वसमभिव्याहृत उत्तरपदार्थेन। निषेधार्थकस्य नयः येन उत्तरपदेन समस्यते तदर्थेनैव अन्वेति, न तु क्रियया। तदा पर्युदासः इत्येवं व्यवहारः। यथा अनद्यतने हिल् अन्यतरस्याम् इत्यादौ। अत्र नयः न क्रियायाम् अन्वयः, किन्तु उत्तरपदार्थेनैव अद्यतनशब्देनैव नयः अन्वयः, न तु क्रियायाम्। यथा वा अनुपसर्जनात्, अत्रापि पर्युदास एव। अनुपसर्जनात् इत्यत्रापि अनद्यतने हिलन्यतरस्याम् इत्यत्र यथा पर्युदासः आश्रितः, तथा अनुपसर्जनात् इति सूत्रेपि पर्युदास एव आश्रितः। यतो हि अनुपसर्जनं यट्टिदादि तदन्तं यददन्तं प्रातिपदिकं तत्र स्त्रियां ङीप् स्यात् इति तत्सूत्रार्थः। प्रधानत्वं विधेर्यत्र प्रतिषेधे अप्रधानता पर्युदासः सविज्ञेयः यत्र उत्तरपदेन नयु इति अभियुक्तैः पर्युदासलक्षणम् उक्तम्। पर्युदासे नयः आरोपितत्वमर्थः। अब्राह्मणः इत्यादि समासेषु नैवयुक्तम् अन्यसदृशाधिकरणे तदाह्यर्थावगतिः इति न्यायेन आरोपितब्राह्मणत्ववान् कः क्षेत्रियः इत्यर्थः आयाति। अतएव ब्राह्मणभिन्नः ब्राह्मणसदृशः क्षत्रियः
इत्यर्थः अभिधीयते। अत एव उत्तरपदार्थस्य प्राधान्यं तत्पुरुषस्य इत्येवं पूर्वाचार्यवचनं यद्वर्तते तत्सङ्गच्छते। एवमेव अतस्मै ब्राह्मणाय अशश्वः इत्यादि अतस्मै स्मायादेशः असः तदोसस्सावनञ्चयोः इत्येवमादीनि सर्वनामकार्याणि प्रवर्तन्ते। एवम् अनेकमन्यपदार्थे सूत्रेपि पर्यदासाश्रियते। तदाश्रयणादेव अनेकं सुबन्तं नाम प्रथमान्तम् अन्यपदार्थे वर्तमानं समस्यति इति सूत्रार्थः सिद्ध्यति। एवं समस्तनयः नाम पर्विदासपक्षे नै समासः, स च समासः समर्थसमासः न तु असमर्थसमासः, उत्तरपदार्थेनैव अन्वयात्। अतः तत्र नयः न क्रियायाम् अन्वयः किन्तु उत्तरपदार्थे एव अन्वयः। यत्र तु उत्तरपदार्थेन नयः न समासः नाम असमस्तनयः तत्र नयर्थस्य क्रियायामेव अन्वयः न तु उत्तरपदार्थेन। वाक्ये नयः असमस्तत्वात् समासयोग्यत्वाभावेन तत्र नयर्थस्य न उत्तरपदार्थेन अन्वयः किन्तु क्रियायामेव अन्वयः। अयमेव प्रसज्यप्रतिषेधपक्षः इति शास्त्रे उक्तम्। अत एव न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। अस्मिन् स्मृतिवाक्ये अक्रोधः अमात्सर्यम् अलोभः अशुभः इत्येवं रीत्या तत्र नया समासः कृतः। व्यस्तप्रयोगः न क्रोधः न मात्सर्यं न लोभः न शुभामतिः। यदि समासः कृतः तर्हि न लोपो नयः इति नकारस्य लोपः स्यात्। अतः असमस्तनैघटितवाक्येषु एतादृशस्मृतिवाक्येषु अपि भवन्ति इति क्रियाध्याहारेण अन्वयः। यतोहि उत्तरपदे भवन्ति इति बहुवचनान्तप्रयोगः वर्तते। अतः न क्रोधो भवति न च मात्सर्यं भवति न लोभो भवति न अशुभा मतिः भवति। एवं रीत्या एकवचनान्ततया विपरिणम्य भवति इति क्रिया अध्याह्रियते। समस्तनयः समव्याहृतपदार्थेनैव अन्वयः। असमस्तनयस्तु धातुपस्थाप्य क्रियायामेव अन्वयः। अत एव समास अयोग्यः इत्युक्तम्। तत्र च कारणं सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इति वार्तिककारैः समर्थसूत्रे उक्तम्। तद्रीत्या समासे तस्य समासस्य असमर्थसमासः इति व्यवहारः। राजपुरुषः इत्यस्य पुनः राजनशब्दार्थस्य विशेषणयोगः न कर्तव्यः। एवं नित्यसमासेष्वपि विशेषणयोगो न तदेव वृत्तस्य विशेषणयोगो न इत्युक्तम्। इदानीं नयर्थ अभावनिष्ठ विशेष्यता निरूपित प्रकारता संबंधेन शाब्दबुद्धित्वावच्छिन्नं प्रति विशेष्यता संबंधेन धातुजन्योपस्थितिः हेतुः इति कार्यकारणभावः असमस्तनैघटितसमासे अवसीयते। असमस्तनीयः धातुपस्थाप्य क्रियायामेव अन्वये पुरुषव्यवस्था च नोपपद्यते। यथा न त्वं पचसि इत्यादौ
नयर्धस्य नामार्थे अन्वयोपगमे सामानाधिकरण्य युष्मतः तिङ्सामानाधिकरण्याभावात् मध्यमपुरुषः न सिद्ध्येत्। अतः असमस्तनयः धातुपातक्रियायामेव अन्वयः तदैव पुरुषव्यवस्था उपपद्यते। एवं नाहं पचामि इत्यत्रापि एवं वचनव्यवस्थापि नोपपद्यते। यथा न युवां पचथः तदभावः इत्यर्थे द्वित्वाद्यभावेन द्विवचनाज्जसिद्धिश्च। किञ्च अत्र पुरुषव्यवस्थापि न सिद्ध्यति इति अपि च प्रथमपुरुषोऽपि न सिद्ध्यति। यथा चैत्रो न पचति इति अत्र चैत्रकर्तृकपाकाभाव एव अनुभूयते। नाम चैत्रकर्तृकपाकाभावः इत्यनेन क्रियायाः अभावः बोध्यते, तद् नामार्थस्य भावः। अतः चैत्रो न पचति इति वाक्येन क्रियाया एव अभावः अनुभूयते। तस्मात् नयर्थस्य क्रियायामेव अन्वयः। एतादृश प्रयोग बलेन अवगम्यते। नयर्थस्य नामार्थान्वये तु चैत्राभावकर्तृकः पाकः इत्यर्थे पाके तत्कृत्कृतकस्य बाधितत्वात् शेषे प्रथमः इति सूत्रविहितः प्रथमपुरुषः न सिद्ध्येत्। प्रथमपुरुषव्यवस्थायाः अनुपपत्तौ वचनव्यवस्थापि नोपपद्यते। चैत्रः न पचति इत्येवम् असमस्तनैघटितवाक्येषु सर्वत्र धातुपस्थाप्य क्रियाया एव निषेधः। एवं रीत्या नयः क्रियाप्रतियोगिक अभावबोधकत्वादेव विद्यमानेऽपि घटे घटो नास्ति इति प्रयोगः लोके प्रसिद्धः। तत्र घटकर्तृक उत्पत्त्यनुकूल व्यापार अभाव एव बोध्यते खलु। वस्तुतः घटो नास्ति इत्यत्र घटाभावकर्तृकत्वस्य धात्वर्थे अबाधेऽपि तद्बोधमनादृत्य घटास्तित्वाभावबोधः अभ्युपगम्यते। यत्र तु वाक्ये तिङन्तक्रियाभावेऽपि अस्तिर्भवन्ति परः प्रयुज्यमानोऽप्यस्ति इति अनभिधिसूत्रस्थभाष्यमनुसृत्य भूतलेन घटः इत्यादि प्रयोगेषु अस्ति इत्यध्याहार्यम्। एवमेव भावलक्षणसप्तम्यापि क्रियायामेव अन्वयः। भावलक्षणसप्तमी विधायकं सूत्रं यस्य च भावेन भावलक्षणम् इति सूत्रम्। तत्र भावो नाम भावना नाम क्रिया इति अर्थः। सूत्रे उभयोः भावशब्दयोः क्रिया इत्यर्थः। एवञ्च यस्य क्रियायाः क्रियान्तरं लक्ष्यते ततः सप्तमी स्यात् इति सूत्रार्थः पर्यवस्यति। यथा गोषु दुह्यमानासु गतः। अत्र ज्ञापकक्रियाणां मध्ये काचित् क्रिया स्वाधारकालेन अन्यां क्रियां परिच्छिनत्ति। चैत्रः कदा गतः इति प्रश्नः। तदा उत्तरम् इदं वाक्यं गोषु दुह्यमानासु गतः इति। क्वचित्तु स्वाधारकाल अव्यवहित पूर्वकालेन अन्यां क्रियां परिच्छिनत्ति। यथा गोषु धोक्ष्यमानासु गतः। स्वाधारकाल अनन्तरकालेन क्रियापरिच्छेदः अत्र। एवमेव गोषु दुग्धासु गतः।
ब्राह्मणेषु अधीयानेषु गतः। अत्र लक्षकत्वसम्बन्धे सप्तमी। वर्तमान दोहन विशिष्टाभिः गोभिः ज्ञाप्य गमनवान् इति गोषु दुह्यमानासु गतः इति वाक्यात् बोधः जायते। तथैव गोदोहनक्रियायाः साक्षात् लक्षकता गवान् तु तदाश्रियत ततश्च गोदोहनदशायां गतः इत्युत्तरम्। गोषु दुग्धासु गतः इति वाक्ये तावत् अतीतदोहनविशिष्टाभिः गोभिः ज्ञाप्य गमनवान् इत्यर्थः आयाति। गोदोहन उत्तरकाले गतः इत्यवगम्यते। यद्यपि लोके ज्ञाप्य ज्ञापक भावरूप लक्ष्य लक्षण भावो प्रसिद्धः। यथा उदिते सूर्ये तमो नष्टः, भूयो भूयो दर्शनाश्रियो प्रसिद्धः, तथा वह्निधूमयोः धूमे सति वह्निर्भवति, यत्र यत्र धूमः तत्र तत्र वह्निरिति व्याप्तिर्दृश्यते खलु लोके। प्रकृते गोषु दुह्यमानासु गतः इत्यादौ गोदोहनं गमनेन सह यदा पुनः पुनः न दृष्टं तदा न तस्य लक्षणं भवति वा इति शङ्का। तथापि प्रकृतिसूत्रे भावलक्षणमित्यत्र लक्षणशब्दः अनुमापकत्वेन अभिमतलिङ्गपर्यायकः इति तु न, किन्तु क्रियानिमित्तकः। लक्ष्यते अनेन इति लक्षणम्। ततश्च तत्तच्छब्दवाच्यत्वेन विवक्षितमेव ज्ञापकत्वम् एतच्छास्त्रप्रवृत्तौ निमित्तम्, न तु तस्य मानान्तरेण नियमतः ग्रहणापेक्षा। अतः नेदं भूयो दर्शनाश्रियम् अतो न दोषः। यथा अग्निषु हूयमानेषु गतः इत्यादौ हवनादिकम् अनिर्ज्ञातकारस्य सकृदपि कालपरिच्छेदनिमित्तं भवति, तत्तु तस्य लक्षणं नाम ज्ञापकं भवति। ततश्च यत्सम्बन्धिना भावेन नाम क्रियया व्यक्त्यन्तरसम्बन्धी भावः नाम क्रिया परिच्छेद्यते, ततः सप्तमी स्यात् इति यशज भावेन भावलक्षणम् इति सूत्रस्य अर्थः पर्यवस्यति खलु। क्रियायाः क्रियान्तरपरिच्छेदकत्वं वस्तुतः न साक्षात् सम्भवति, यतो हि धातुपस्थाप्य क्रियायाः असत्वरूपत्वात् तद्वाचकस्य अप्रातिपदिकत्वेन ततः सत्वं असम्भवाच्च। अतः अन्यद्वारेव तद्वाच्यं स च क्रियाश्रिय एव, सोऽपि देशो वा कालो वा। तस्मात् निर्ज्ञात देशकालक्रिया अनिर्ज्ञात देशकालक्रियायाः सम्बन्धिदेशकालपरिच्छेदकत्वेन लक्षणं भवितुमर्हति। तथा च यत्सम्बन्धिन्या निर्ज्ञातदेशकालया यया क्रियया अनिर्ज्ञातदेशकालायाः देशकालपरिच्छेदाख्यं लक्षणं क्रियते, तस्याः क्रियायाः कर्तृकर्मणश्च वाचकात् सप्तमी इति यशज भावेन भावलक्षणम् ई सूत्रस्य निर्गलितो सूत्रार्थः। उक्तोदाहरणेषु ज्ञाप्य ज्ञापकभावः सप्तम्यर्थः। तस्मात् तत्र प्रकृत्यर्थस्य स्ववृत्तिसमभिव्याहृत पदार्थक्रियाद्वारकसम्बन्धेनैव अन्वयः वक्तव्यः। अतएव अस्य क्रियायामेव अन्वयः। यशजभावेन भावलक्षणमिति सूत्रे
భావలక్షణం ఇది పదేన క్రియాద్వారక సంబంధేన ఎన్నిష్ట లక్షకతా నిరూపితము లక్ష్యత్వము క్రియాంతరనిష్టము తతః సప్తమీ ఇది సూత్రస్య అర్థः అవగమ్యతే తదేవ తాత్పర్యం. ఏవమేవ షష్ఠీ చానాదరే యత్ సూత్రవిహిత షష్ఠీ సప్తమ్యర్థయోరపి క్రియాయామేవ అన్వయः. अस्मिन् सूत्रे षष्ठी चानादरे इति सूत्रे चकारः दृश्यते, चकारः वर्तते. चकारबलात् सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इत्यनुकृष्यते. एवञ्च एवमेव यस्य च भावेन भावलक्षणम् इति सूत्रं च अनुवर्तते. सूत्रे अनादरे इति विषयसप्तमी ततश्च अनादराधिक्ये गम्यमाने यस्य क्रियया क्रियान्तरं लक्ष्यते ततः षष्ठी सप्तम्यौ स्तः इति सूत्रार्थः. यथा रुदतिर् प्राव्राजीत् रुदतः प्राव्राजीत् उभयविधमपि प्रयोगः साधु. रुदति रुदतो वा प्राव्राजीत् ఇది సిద్ధాంతకౌముద్యాం వర్తతే ఖలు. రుదతి ప్రావ్రాజీత్ రుదతః ప్రావ్రాజీత్. అత్ర ఉభయత్ర జ్ఞాప్యజ్ఞాపకభావः షష్ఠీసప్తమ్యోరర్థः. అనాదరవిశిష్టం ప్రవ్రజనం ధాత్వర్థः. షష్ఠీసప్తమ్యో తు తాత్పర్యగ్రాహకौ కేవలం. अनादरस्य प्रत्याशच्च पुर्तादि विषयकः तथा च वर्तमान रोदन क्रिया विशिष्ट पुत्रादि ज्ञाप्यमान अनादर विशिष्टं प्रव्रजनम् वैशिष्ट्यञ्च सामानाधिकरण्य स्वोत्तरकार्यकत्वाभ्याम् एवञ्च रोदनकर्तृ पुत्रादि ज्ञाप्यमान आदर विशिष्टं अनादर विशिष्टं प्रव्रजनमिति बोधः. अतः अत्रापि षष्ठीसप्तम्योरर्थस्य ज्ञाप्यज्ञापकभावस्य च क्रियायामेव अन्वयः सुस्पष्टः. क्रियायामन्वयः इति खलु सर्वेषां कारकाणां क्रियायामेव अन्वयः. तत्र क्रियाशब्दस्य को वा अर्थः? क्रियाशब्दस्य फलमिति वा अथवा क्रिया इत्येव वा इति विचारे क्रिया इति शब्दः यौगिकः एवं रूढिश्च. क्रियत असौ इति क्रिया प्रकृति प्रत्यय शक्ति अनुसंधाय यौगिकः अर्थबोधको भवति. एवं प्रकृति प्रत्यय शक्ति अनुसंधान एव यौगिकः अर्थबोधकः. एवं प्रकृति प्रत्यय शक्ति अननुसंधाय अर्थबोधक शब्दः रूढ़ि शब्दः. यत्र तावत् प्रकृति प्रत्यय शक्तेः अनुसंधानं स शब्दः यौगिकः शब्दः. यत्र तावत् प्रकृति प्रत्यय शक्तेः अननुसंधानं स शब्दः रूढ़ि शब्दः इति अनयोर्भेदः. नाम प्रकृति प्रत्यय ज्ञानपूर्वकत्वेनैव यौगिकः शब्दः अर्थप्रतीतिजनको भवति. रूढ़ि शब्दस्तु तन्निरपेक्षेव अर्थबोधको भवति. यौगिकत्वे क्रिया नाम धात्वर्थः इत्यर्थः आयाति. धात्वर्थं च फलमेव इति तत्रैव क्रियायाम् अन्वयः. एवञ्च क्रियायाम् अन्वयः इत्यस्य धात्वर्थफले अन्वयः इत्यर्थः आयाति. न तु धात्वर्थव्यापारे इति
तर्हि धातुर्धवि आपारे अन्वयः धातुर्धवि आपारे अन्वयः इति कथं वक्तुं शक्यते वैयाकरणैः इति शङ्का च जायते। यदा रूढिशक्तिस्वीकारे शक्तिग्रहणमात्रेण उपस्थितिरिति शीघ्रोपस्थितिकतया योगशक्त्या रूढशक्तिः बलीयसी तदेव उक्तं योगाद्रूढैर्बलीयस्तमिति अभियुक्तैः। एवं रीत्या यौगिकार्थम् अनादृत्य अनपेक्ष्य अविवक्षया रूढ्यर्थाश्रयणे नैमित्तिकं तु उत्तरात्मौ आनन्तर्यात् प्रतीयते इति भगवतः जैमिनिमहर्षिणः सूत्रमेव अत्र प्रमाणम्। यौगिकार्थम् अनादृत्य रूढ्यर्था आश्रयणे महर्षिवचनमेव महर्षिसूत्रमेव प्रमाणं भवति। यथा चेत् सामगानाभ्यन्तरादि सामयोनीनामेव पाठात्मकः एको ग्रन्थः छिन्दो नामकः इति अस्ति। तथा एकस्य साम्नः योनिपाठात् अनन्तरमपि योनिभूत ऋग्द्वयपाठः क्वचित् एकपाठोऽपि ततः सामान्तरयोनिपाठः इत्येवं तदुत्तर ऋक्पाठात्मकः अपरो ग्रन्थः यः सः स एव उत्तराग्रन्थः इत्युच्यते। तथैव व्यवहारः वर्तते। एवं स्थिते यज्जन्यां तदुत्तरयोः गायति यज्जन्यां तदुत्तरयोर्गायति इति वाक्ये किं योनिग्रन्थपठितयोरुत्तरयोः उत्तराग्रन्थपठितयोर्वा इत्येवं संशयः तत्र जातः। तत्र उत्तरशब्दस्य सम्बन्धशब्दत्वादेव योनेः परतः पठिता सैव उत्तरा भवितुमर्हति। ततश्च योनिपाठापेक्षया रथन्तरयोनेः परतः बृहद्योनेः पठितत्वात् तस्यामेव गानम् इत्यर्थः लभ्यते। एतत् सर्वं यौगिकार्थमाधाय एव वक्तुं शक्यते। तदा भगवता जैमिनिना समाधानमुक्तं नैमित्तिकं तु उत्तरात्मौ आनन्तर्यात् प्रतीयते। अत्र तावत् रूढ्यर्थमेव स्वीकार्यं न तु यौगिकार्थः स्वीकार्यः इत्येवं सिद्धान्तितं महर्षिणा। नैमित्तिकः संज्ञानिमित्तमेव उत्तरात्मम् आनन्तर्यात् प्रतिसम्बन्ध्यपेक्षाकृत व्यवधानाभावात् इत्यर्थः। रथन्तरमिति सामवेदीय मंत्रविशेषः। तथा च यौगिकार्थापेक्षया संज्ञाशब्दस्य अनन्यापेक्षत्वेन शीघ्रोपस्थितित्वाच्च रूढशक्तेः बलवत्वात् उत्तरानामकग्रन्थपठितरुक्ष्वेव रथन्तरङ्गेयम् इति भगवतः जैमिनेः सिद्धान्तः। तद्वदेव प्रकृतेपि क्रियाशब्दस्य यौगिकार्थमाश्रित्य फलम् इत्यर्थकथनु अयुक्तमेव इत्यवगम्यते। तस्मात् रूढशक्त्या क्रियाशब्दः भवनार्थक एव। पक्ता पाचकः पक्वः इत्यादौ कारकस्य धात्वर्थापेक्षया प्राधान्य अवगमेपि तस्य अस्ति तिष्ठति उच्यति गच्छति इत्यादि पदान्तरबोध्ये अर्थे अप्रधानमेव। यतोहि तत्रापि अध्याहारः वर्तते, क्रियाध्याहारः पाचकः अस्ति इत्येवं रीत्या न तु कदापि कारकस्य सर्वात्मना प्रधानभावः। एवञ्च फलस्यापि
भावनायामेव अन्वयः सर्वेषां कारकाणां भावनायामेव अन्वयः सम्बुद्ध्यर्थादीनाञ्च भावनायामेव अन्वयः संबोधनान्तार्थस्य इत्यष्टकस्य क्रियायाम् अन्वये एव यः शब्दः यत्रार्थे व्याकरणस्मृत्या व्युत्पादितः नाम प्रकृतिप्रत्यय विभागपूर्वकतया ऋषिवचनमनुसृत्यैव व्याकरणस्मृत्या नाम तत्तदृषिवचन मुनित्रयवचनमनुसृत्यैव यस्मिन् अर्थे यः शब्दः व्युत्पादितः स शब्दः तस्मिन् अर्थे साधुः इति पुण्यजनयोग्यं साधुत्वं सिद्ध्यति। एतावत्पर्यन्तम् अस्मिन् पाठे सारभूततया प्रसज्य पर्युदास इति नैसमासविषये द्वैविध्यं समस्तनयः कुत्र अन्वयः असमस्तनयः कुत्र अन्वयः असमस्तनयः धात्वर्थक्रियायामेव अन्वयः न तु ससमव्याहृत उत्तरपदार्थेन एवं यस्य भावेन भावलक्षणम् इति सूत्रबोधित सप्तम्याः धात्वर्थक्रियायामेव अन्वयः तथा षष्ठीचानादरे इति सूत्रविहित षष्ठी सप्तम्यर्थयोरपि क्रियायामेव अन्वयः वक्तव्यः। क्रियायाम् अन्वयः इत्यत्र क्रियाशब्दस्य को वार्थः योगार्थमाश्रित्य फलमिति वा रूढ्यर्थमाश्रित्य व्यापारयति वा तत्र योगाद्रूढेर्बलीयस्त्वात्तु इति न्यायमनुसृत्य क्रियाशब्दः व्यापारपरः धात्वर्थपरः इत्येवं सिद्धान्तः। अत्र च जैमिन्यादिमहर्षीणां वचनप्रामाण्यम् इत्येते विषयाः शास्त्रमनुसृत्यैव मुनित्रीयवचनमनुसृत्यैव विचारिताः इति।